शतमेदिनी श्रेयसि जातस्ते दिव्यासौ तव राघवा विख्यातपौरुषम् दीर्घबाहुं महासत्त्वं मत्तमातङ्गगामिनम् चन्द्रकान्ताननं राममतीव प्रियदर्शनम् रूपौदार्यगुणैः पुंसान् दृष्टिचित्तापहारिणम् धर्माभितप्ताः पर्जन्यम् ह्लादयन्तमिव प्रजाः तर्पसमायान्तम् पश्यमानो नराधिपः सुमन्त्रस्तम् राघवम् स्यन्दनोत्तमा पितुः समीपम् गच्छन्तम् प्रामस्वम् श्रावयन् रामो ववन्दे चरणौ पितुः दृष्ट्वा प्रणतम् पार्श्वे कृताञ्जलिपुटम् नृपः याञ्जलौ समाकृष्य ससजे प्रियमात्मजम् तस्मै चाभ्युदितम् सौम्यम् मणिकाञ्चनभूषितम् विदेश राजा रुचिरम् रामाय वरमासनम् तदासनवरम् प्राप्य व्यदीपयत राघवः एव प्रभया मेरुन्द्रमिव कश्यपः ज्येष्ठायामसि मे पत्न्याम् सदृशमजः प्रियः यतस्त्वया प्रजाश्चेमा स्वगुणैरनुरञ्जिताः त्वम् पुष्ययोगेन यौवराज्यमवाप्नुहि आवतस्त्वम् प्रकृता शीघ्रमभ्येत्य कौसल्यायै न्यवेदयन् साहिरण्यम् जगाश्चैवरत्तानि विविधानि च यादिदेशप्रियाख्येभ्यः कौसल्या प्रमदोत्तमा परिपूजितः ते चापि पौरा नृपतेर्वचस्तच्छ्रुत्वा तदा लाभमिवेष्टमाशु नरेन्द्रमामन्त्र्य गृहाणि गत्वा देवान् समानर्चुरति प्रहृष्टाः श्रीमद्रामायणे अयोध्याकाण्डे तृतीयः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय राम स्वाहा श्रीरामायेदन्नमः इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संवितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते। रमण गोविंद गोविन्द। ओम अथ अयोध्याकाण्डे चतुर्थः सर्गः विष्णुर्विष्णुर्विष्णुः मात्राशीः परिग्रहः ओम गतेष्वथ नृपो भूयः पौरेषु सह मन्त्रिभिः मन्त्रयित्वा ततश्चक्रे निश्चयज्ञः सुनिश्चयम् स्वदेव पुष्यो भविताश्वोऽभिषेच्यस्तु मे सुतः रामो राजीवपत्राक्षो यौवराज्य इति प्रभुः अथान्तर्गृहमाविश्य राजा दशरथस्तदा सूतमाज्ञापयामास रामम् पुनरिहानय स तद्वाक्यम् सूतः पुनरुपाययो रामस्य भवनं शीघ्रं राममानयितुम् पुनः स्थैरावेदितं तस्य रामायागमनम् पुनः श्रुत्वैव चापि रामस्तं प्राप्तं शङ्कान्वितोऽभवत् चैनं त्वरितं रामो वचनमब्रवीत् यदा गमनकृत्यन्ते भूयस्तद्ब्रूह्य शेषतः उवाच ततः सूतो राजा त्वां द्रष्टुमिच्छति श्रुत्वा प्रमाणमत्र त्वं गमनायेतराय वा सूतवचः श्रुत्वा रामो तत्परयान्वितः प्रययौ राजभवनं पुनर्द्रष्टुन्नरेश्वरम् श्रुत्वा समनुप्राप्तं रामं दशरथो नृपः प्रवेशयामास गृहं विवक्षुः प्रियमुत्तमम् प्रविशन्नेव च श्रीमान् राघवो भवनं पितुः ददर्श पितरं दूरात् प्रणिपत्य कृताञ्जलिः प्रणमन्तं समुत्थाप्य तं परिष्वज्य भूमिपः प्रदिश्य चास्मै रुचिरमासनं पुनरब्रवीत् रामवृद्धोऽस्मि दीर्घायुर्भुक्ता भोगामयेप्सिताः नवद्भिः क्रतुशतैस्तथेष्टं भूरि दक्षिणैः जातमिष्टमवत्यं नेत्पमद्यानुपमं भुवि दत्तमिष्टमधीतं च मया पुरुषसत्तमा अनुभूतानि चेष्टानि मया वीरसुखान्यपि देवर्षिपितृविप्राणामनृणोऽस्मि तथात्मनः चिन्मम कर्तव्यं तवान्यत्राभिषेचनात् अतो यत्त्वामहं ब्रूयात् तन्मे त्वं कर्तुमर्हसि अद्य प्रकृतयः सर्वास्त्वामिच्छन्ति नराधिपम् अतः स्वां युवराजानमभिषेक्ष्यामि पुत्रका अपि चाद्याशुभान् रामस्वप्नान् पश्यामि दारुणान् निर्घातादिवोल्का च पततीह महास्पना स्तब्धं च मे रामनक्षत्रं दारुणैर्ग्रहैः आवेदयन्ति दैवज्ञाः सूर्याङ्गारकराहुभिः प्रायेण हि निमित्तानामीदृशानां समुद्भवे राजा मृत्युमवाप्नोति घोरां वा पदमृच्छति यावदेव मे चेतो न विमुह्यति राघवा तावदेवाभिषिञ्चस्व चला हि प्राणिनां मतिः अद्य चन्द्रोऽभ्युपगतः पुष्यात् पूर्वं पुनर्वसु पुष्ययोगन्निरतं वक्ष्यन्ते दैवचिन्तकाः तत्र पुष्येऽभिषिञ्चस्व मनस्वरयेव माम् ओम अथ अयोध्याकाण्डे दशमः सर्गः कैकेय्यनुनयः
ॐ विदर्शिता यदा देवी कुब्जया पापया पुरुषम् तदा शेते स्म सा भूमौ दिग्धविद्धेव किन्नरी मनसा कृत्यं सा सम्यगिति भामिनी मन्थरायै शनैः सर्वमाचचक्षे विचक्षणा निश्चयं कृत्वा मन्थरा वाक्यमोहिता नागकन्येव निष्पस्य दीर्घमुष्णं च भामिनी परमन्तयामास मार्गमात्मसुखावहम् सा सुहृच्चार्थकामा च तन्निशम्य सुनिश्चयम् बभूव परमप्रीता सिद्धिं प्राप्येव मन्थरा सामर्षिता देवी सम्यक् कृत्वा विनिश्चयम् संविवेशा बला भूमौ निवेश्य भ्रुकुटीमुखे ततश्चित्राणि माल्यानि दिव्यान्याभरणानि च विद्धानि कैकेय्या तानि भूमिं प्रपेदिरे तया तान्यपविद्धानि माल्यान्याभरणानि च शोभयन्त वसुधान् नक्षत्राणि यथा नभः क्रोधागारे निपतिता सा बभौ मलिनाम्बरा एकवेणीं दृढं बद्धा गतसत्त्वेव किन्नरी आज्ञाप्यतु महाराजो राघवस्याभिषेचनम् स्थानमनुज्ञाप्य प्रविवेश निवेशनम् अद्य रामाभिषेको वै प्रसिद्ध इति जज्ञिवा प्रियार्हां प्रियमाख्यातुं विवेशान्तः पुरं वशी कैकेय्या गृहं श्रेष्ठं प्रविवेश महायशः भ्रमिवाकाशं राहुयुक्तं निशाकरः शुकबर्हिण संघुष्टं क्रौञ्चहं सरुतायुतं वादित्रवरसङ्घुष्टं कुब्जावामनिकायुतम् लतागृहैश्चित्रगृहैश्चम्पकाशोकशोभितैः लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय राम जय जय राम स्वाहा श्रीरामायेदन्न मम इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संविदं यः पठेत् रामचरितं सर्वपापैः परिच्युतम् अनर्थरूपा सिद्धार्था ह्यभीता भयदर्शिनी पुनराकारयामास तमेव परमङ्गना कथसे महाराज सत्यवादी दृढव्रतः मम क्षेमं वरं कस्मात् विधारयितुमिच्छसि एवमुक्तस्तु कैकेय्या राजा दशरथस्तदा युवाच ततः क्रुद्धो मुहूर्तं विह्वलन्निव ऋते मयि गते रामे वनं मनुजपुङ्गवे तानार्ये ममामित्रे सकामा भव कैकयी स्वर्गेऽपि खलु रामस्य कुशलं दैवतैरहम् प्रत्यादेशादभिहितं धारयिष्ये कथं बत कैकेय्या प्रियकामेन रामः प्रव्राजितो वनम् यदि सत्यं ब्रवीम्येतत्तदसत्यं भविष्यति अपुत्रेण मया पुत्रश्रमेण महता रामो लब्धो महाबाहुः स कथं त्यज्यते मया शूरश्च कृतविद्यश्च जितक्रोधः क्षमापरः कथं कमलपत्राक्षो मया रामो विवास्यते कथमिन्दीवरश्यामं दीर्घबाहुं महाबलम् अभिराममहं रामं प्रेषयिष्यामि दण्डकान् दुःखैरनुचितस्य च दुःखन्नामानुपश्येयं कथं रामस्य धीमतः दुःखमनुत्पाद्य मम सङ्क्रमणं भवेत् अदुःखार्तस्य रामस्य ततः सुखमवाप्नुयात् शंसे पापसङ्कल्पे रामं सत्यपराक्रमम् किं विप्रियेण कैकेयी प्रियं योजयसे मम कीर्तिरतुलालोके ध्रुवः परिभवश्च मे तथा विलपतस्तस्य परिभ्रमितचेतसः हस्तमभ्यागमत्सूर्यो रजनीशाभ्यवर्तत सात्रियामा तथार्तस्य चन्द्रमण्डलमण्डिता राज्ञो विलपतस्तस्य नव्यभासत शर्वरी तथैवोष्णं विनिष्पस्य वृद्धो दशरथो नृपः विललापार्तवद्दुःखं गगनासक्तलोचनः न प्रभातं त्वयेच्छामि निशे नक्षत्रभूषणे प्रियतां मे दया भद्रे रचितोऽयं मयाञ्जलिः अथमागम्यतां शीघ्रं नाहमिच्छामि निर्घृणा प्रशंसां कैकेयीं द्रष्टुं यत्कृते व्यसनं महत् एवमुक्त्वा ततो राजा कैकेयीं संयताञ्जलिः साधयामास पुनः कैकेयीविदमब्रवीत् साधुवृत्तस्य दीनस्य त्वद्गतस्य गतायुषः साधक्रियतां देवि मम राज्ञो विशेषतः शून्येन खलु शुश्रोणिमयेदं समुदाहृतं गुरु साधु प्रसादं मे बाले सहृदयाह्यसि प्रसीद देवि रामो मे त्वत्तत्तं राज्यमव्ययम् तापाङ्गे यशः परमवाप्स्यसि मम रामस्य लोकस्य गुरूणां भरतस्य च तद्गुरुश्रोणि कुरु चारुमुखे क्षणे विशुद्धभावस्य हि दुष्टभावाताम्रे क्षणस्याश्रुकलस्य राज्ञः विचित्रं करुणं विलापं भर्तुर्नृशंसा न चकारवाक्यम् ततः स राजा पुनरेव मूर्छितः प्रियामतुष्टां प्रतिकूलभाषिणीं
विमुक्ष्य पुत्रस्य विवासनं प्रतिक्षितौ विसंज्ञो निपपातु दुःखितः इतीव राज्ञो व्यथितस्य सा निशा जगाम घोरं श्वसतो मनस्विनः विबोध्यमानः प्रतिबोधनं तदा निवारयामास स राजसत्तमः इति श्रीमद् रामायणे अयोध्याकाण्डे त्रयोदशः सर्गः। ॐ आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। ॐ श्रीराम जय राम जय जय राम स्वाहा श्रीरामायण इदं पवित्रं पापघ्नं पुण्यं वेदैश्च सन्निधं पठेत् रामचरितं सर्वपापैः प्रमुच्यते। रमारमण गोविंद गोविन्द। जय बोलो श्री सीतारामचंद्र प्रभु की जय। पवन सुत हनुमान की जय। सच्चिदानंद गुरुमूर्ति की जय। श्रीराम जय राम जय जय राम। अथ अयोध्याकाण्डे चतुर्दशः सर्गः कैकेय्युपारम्भः। ॐ पुत्रशोकार्दितं पापाविसंज्ञं पतितं भुवि चेष्टमानमुद्वीक्ष्य सैक्ष्वाकमिदमब्रवीत् कृत्वेव किमिदं मम संश्रुत्य संश्रवम् शेषे क्षितितले सन्नस्थित्यां स्थातुं त्वमर्हसि। आहुः सत्यं हि परमं धर्मं धर्मविदो जनाः सत्यमाश्रित्य च मयात्मन् धर्मं प्रतिचोदितः। संश्रुत्यशैव्यश्येनाय स्वान्तनं जगतीपतिः प्रदाय पक्षिणे राजा जगामगतिमुत्तमाः। ह्यलर्कस्तेजस्वी ब्राह्मणे वेदपारगे याचमाने स्वके नेत्रे उद्धृत्या विमना ददौ। सरितान्तुपतिः स्वल्पां मर्यादां सत्यमन्वितः सत्यानुरोधात् समये वेलां स्वान्नातिवर्तते। सत्यमेकपदं ब्रह्म सत्ये धर्मः प्रतिष्ठितः सत्यमेवाक्षया वेदाः सत्येनैवाप्यते परम्। सत्यं समनुत्तुस्व यदि धर्मे धृतामतिः तवरः सफलो मेस्तु वरतो ह्यसि सत्तमः। धर्मस्यैवाभिकामार्थं मम चैवाभिचोदना प्रव्राजय सुतं रामन्त्रिः खलु त्वां ब्रवीम्यहम्। समयं च ममाद्ये मं यदि त्वं न करिष्यसि अग्रतस्ते परित्यक्ता परित्यक्ष्यामि जीवितम्। एवं प्रचोदितो राजा कैकेय्या निर्विशङ्कया नाशकत्पाशमुन्मोक्तुं बलिरिन्द्रकृतं यथा। भ्रान्तहृदयश्चापि विवर्णवदनो भवत् सधुर्यो वै परिस्पन्दन् युगचक्रान्तरं यथा। वित्तलाभ्यां च नेत्राभ्यां पश्यन्निव स भूपतिः कृच्छ्राद्धैर्येण संस्तभ्य कैकेयीमिदमब्रवीत्। यस्ते मन्त्रकृतः पाणिरग्नौ पापे मया धृतः तन्त्यजामि स्वयं चैव तव पुत्रं सह त्वया। रजनी देवि सूर्यस्योदयनं प्रति अभिषेकाय हि जनः परयिष्यति मां ध्रुवम्। रामाभिषेकसंभारैस्तदर्थमुपकल्पितैः रामः कारयितव्यो मे मृतस्य सलिलक्रिया। या सपुत्रया नैव कर्तव्या सलिलक्रिया हन्तास्य शुभाचारे यदि रामाभिषेचनम्। शक्तोऽद्यास्म्यहं द्रष्टुं दृष्ट्वा पूर्वं तथा मुखम् हतहर्षं निरानन्दं पुनर्जनमवाङ्मुखम्। तां तथा ब्रुवतस्तस्य भूमिपस्य महात्मनः प्रभाता शर्वरी पुण्या चन्द्रनक्षत्रशालिनी। पापसमाचारा कैकेयी पार्थिवं पुनः उवाच परुषं वाक्यं वाक्यज्ञारोषमूर्च्छिता। इदं भाषसे राजन् वाक्यं गररुजोपमम् आनाययितुमक्लिष्टं पुत्रं राममिहार्हसि। राज्ये मम सुतं कृत्वा रामं वनेचरम् निःसपत्नां च मां कृत्वा कृतकृत्यो भविष्यसि। सतुन्न इव तीक्ष्णेन प्रतोदेन हयोत्तमः राजा प्रचोदितो भीक्ष्णं कैकेय्या वाक्यमब्रवीत्। धर्मबन्धेन बद्धोऽस्मि नष्टा च मम चेतना ज्येष्ठं पुत्रं प्रियं रामं द्रष्टुमिच्छामि धार्मिकम्। ततः प्रभातां रजनीमुदिते च दिवाकरे पुण्ये नक्षत्रयोगे च मुहूर्ते च समागते। वसिष्ठो गुणसम्पन्नः शिष्यैः परिवृतः सदा उपगृह्याशु सम्भारान् प्रविवेश पुरोत्तमम्। सिक्तसम्मार्जितपथां पताकोत्तमभूषिता विचित्रकुसुमाकीर्णां नानास्रग्भिर्विराजितां। संहृष्टमनुजोपेतां समृद्धविपणापणा महोत्सवसमाकीर्णां राघवार्थे समुत्सुका। चन्दनागरुधूपैश्च सर्वतः परिधूषिता तां पुरीं समतिक्रम्य पुरन्दरपुरोपमा। दर्शान्तः पुरं श्रीमान् नानाद्विजगणायुतां पौरजानपदाकीर्णं ब्राह्मणैरुपशोभितम्। यज्ञविद्भिः
सम्पूर्णं सदस्यैः परिमार्चितैः तदन्तः पुरमासाद्यव्यतिचक्रामतञ्जनम् वसिष्ठः परमप्रियः परमर्षिभिरावृतः सर्वपश्यद्विनिष्क्रान्तम् सुमन्त्रम् नाम सारथिम् वारे वृजसिंहस्य सचिवं प्रियदर्शनम् तमुवाच महातेजाः सूतपुत्रम् विशारदम् वसिष्ठः क्षिप्रमाचक्ष्मनुपतेर्मामिहागतम् इमे गङ्गोदकघटाः सागरेभ्यश्च काञ्चन औदुम्बरम् भद्रपीठमभिषेकार्थमाहृतम् सर्वबीजानि गन्धाश्च रत्नानि विविधानि च शौद्रम् दधिघृतम् लाजादर्भाः सुमनसः पयः अष्टौ च कन्या रुचिरामत्तश्च परवारणः चतुरश्वोऽर्थः श्रीमान् विस्त्रिंशो धनुरुत्तमम् वाहनम् नरसंयुक्तम् छत्रम् च शशिसन्निभम् श्वेते च बालव्यजने भृङ्गारश्च हिरण्मयः हेमदामपि नद्धश्च ककुद्मान् पाण्डरो वृषः केसरी च चतुर्दंष्ट्रो हरिश्रेष्ठो महाबलः सिंहासनम् व्याघ्रतनुः समिद्धश्च हुताशनः सर्वमादित्रसङ्घाश्च वेश्याश्चालङ्कृता स्त्रियः आचार्या ब्राह्मणा गावः पुण्याश्च मृगपक्षिणः पौरजानपदश्रेष्ठा नैगमाश्च गणैः सह एते चान्ये च बहवः प्रीयमाणाः प्रियं अभिषेकाय रामस्य सह तिष्ठन्ति पार्थिवैः वरयस्व महाराजं यथा समुदिते हनि पुण्ये नक्षत्रयोगे च रामो राज्यमवाप्नुयात् इति तस्य वचः श्रुत्वा सूतपुत्रो महात्मनः नृपतिशार्दूलम् प्रविवेश निवेशनम् तन्तु पूर्वोदितं वृद्धं द्वारस्था राजसम्मताः कुलभिसंरोद्धुम् राज्ञः प्रियचिकीर्षवः समीपस्थितो राज्ञस्तामवस्थामज्ञिवाभिः परमतुष्टाभिरभिष्टोतुम् प्रचक्रमे ततः सूतो यथा कालम् पार्थिवस्य निवेशने सुमन्त्रः प्राञ्जलिर्भूत्वा तुष्टाव जगतीपतिम् यथा नन्दति तेजस्वी सागरो भास्करोदये प्रीतः प्रीतेन मनसा तथा नन्दयनः स्वतः रमस्यान्तु वेलायामभितुष्टावमातलिः सोजयद्दानवान् सर्वान् तथा त्वाम् बोधयाम्यहम् वेदाः सहाङ्गविद्याश्च यथा ह्यात्मभुवम् विभुम् ब्रह्माणम् बोधयन्त्यद्य तथा त्वाम् बोधयाम्यहम् आदित्यः सह चन्द्रेण यथा भूतधराम् शुभा बोधयत्यद्य पृथिवीम् तथा त्वाम् बोधयाम्यहम् उत्तिष्ठाशु महाराज कृतकौतुकमङ्गलः विराजमानो वपुषा मेरोरिव दिवाकरः सोमसूर्यौ च काकुत्स्थशरवैश्रवणावपि वरुणश्चाग्निरिन्द्रश्च विजयम् प्रदिशन्तु ते तथा भगवती रात्रिरहस्यमुपस्थितम् बुद्ध्यस्वराजशार्दूल कुरु कार्यमनन्तरम् उदतिष्ठत रामस्य समग्रमभिषेचनम् मूलजानपदैश्चापि नैगमैश्च कृतात्मभिः स्वयं वसिष्ठो भगवान् ब्राह्मणैः सह तिष्ठति क्षिप्रमाज्ञाप्यताम् राजन् राघवस्याभिषेचनम् यथा ह्यपाला पशवो यथा सेना ह्यनायकाः यथा चन्द्रम् विना रात्रिर्यथा गावो विना वृषम् एवं हि भविता राष्ट्रं यत्र राजा न दृश्यते इति तस्य वचः श्रुत्वा सान्त्वपूर्वमिवार्थवत् अभ्यकीर्यत शोकेन भूय एव महीपतिः ततः स राजा तम् सूतम् सन्नहर्षसुतम् प्रति शोकरक्ते क्षणः श्रीमानुद्वीक्ष्योवाच धार्मिकः वाक्यैस्तु खलु मर्माणि मम भूयो निकृन्तसि सुमन्त्रः करुणं श्रुत्वा दृष्ट्वा दीनं च पार्थिवम् गृहीताञ्जलिः प्रह्वस्तस्माद्देशादपाक्रमत् यदा वक्तुं स्वयं देवान्न शशाकमहीपतिः तदा सुमन्त्रम् मन्त्रज्ञा कैकेयी प्रत्युवाचः सुमन्त्रराजा रजनीं रामहर्षसमुत्सुकः प्रजागरपरिश्रान्तो निद्रायापशमे इव तद्गच्छत्वरितं सूतराजपुत्रं यशस्विनं राममानय भद्रं तेनात्र कार्या विचारणा समन्यमानः कल्याणं हृदयेन नन्द च निर्जगाम च सम्प्रीत्या त्वरितो राजशासनात् सुमन्त्रश्चिन्तयामास त्वरितं चोदितस्तया यत्तं रामोऽभिषेकार्थमिहायास्यति धर्मवित् इति सूतो मतिं कृत्वा हर्षेण महता वृतः निर्जगाम महाबाहो राघवस्य दिदृक्षया सागरह्रदसङ्काशात् सुमन्त्रोऽन्तः पुराच्छुभाष्क्रम्य जनसंवादं ददर्शद्वारमग्रतः ततः पुरस्तात् सहसा विनिर्गतो महीपतीन् द्वारगतान् विलोकयन् दर्शपौरान् विविधान् महाधनान् उपस्थितान् द्वारमुपेत्य विष्टितान् इति श्रीमद् रामायणे अयोध्याकाण्डे 14 सर्गः आपदामपहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीराम भूयो भूयो नमाम्यहम् ॐ श्रीराम जय राम स्वाहा श्रीरामायेतन्नमः इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितं यः पठेद् रामचरितं रामचरितं सर्वपापैः प्रमुच्यते
श्रीभद्रमारमण गोविन्द गोविन्द तुष्टावास्य तदा वंशं प्रविश्य च विशाम्पतेः यन्द्रेन्द्रस्य तदा साध्यव्यतिष्ठता सोत्यासाद्यतु तद्वेष्मतिरस्करणिमन्तरा आशीर्भिर्गुणयुक्ताभिरभितुष्टावराघवम् सोमसूर्यौ च काकुत्स्थशिवमयि श्रवणामपि वरुणश्चाग्निरिन्द्रश्च विजयम् प्रदिशन्तु ते तथा भगवती रात्रिरः शिवमुपस्थितम् बुद्ध्यस्वनुपशार्दूलगुरुकार्यमनन्तरम् ब्राह्मणाबलमुख्याश्च नैगमाश्चागता नृपा दर्शनन्तेऽभिकाङ्क्षन्ते प्रतिबुध्यस्व राघवा स्तुवन्तम् तदा सूतं स्वमन्त्रम् मन्त्रकोविदम् प्रतिबुध्य ततो राजा इदं वचनमब्रवीत् राममानय सूतेति यदस्य भिहितो नया किमिदं कारणं येन ममाज्ञा प्रतिहन्यते न चैव सम्प्रसुप्तोऽहमानयेहाशु राघवम् इति राजा दशरथः सूतं तत्रान्वशात् पुनः स राजवचनं श्रुत्वा शिरसा प्रतिपूज्यतम् निर्जगामनुपावासान् मन्यमानः प्रियं महत् प्रपन्नो राजमार्गं च पताकाध्वजशोभितम् पृष्टः प्रमुदितः सूतो जगामाशु विलोकयन् सूतस्तत्र शुश्राव रामाधिकरणाः कथा अभिषेचन संयुक्ताः सर्वलोकस्य हृष्टवत् ततो ददर्श रुचिरं कैलासशिखरप्रभम् नामवेश्मसुमन्त्रस्तु चक्रवेश्मसमप्रभम् महाकवाटसंयुक्तं वितर्दितशोभितम् काञ्चन प्रतिमैकाग्रं मणिविद्रुमतोरणम् शारदाभ्रघनप्रख्यं दीप्तं मेरुगोपमम् मणिभिर्वरमाल्यानां सुमहद्भिरलङ्कृतम् मुक्तामणिभिराकीर्णं चन्दनागरुधूपितम् गन्धान् मनोज्ञान् विसृजद्दार्दुरं शिखरं यथा सारसैश्च मयूषैश्च निनद्भिर्विराजितम् सुहृदेहामगाकीर्णं सुकीर्णं भक्तिभिस्तथा मनश्चक्षुश्च भूतानामाददत्तिग्मतेजसा जलभास्कर संकाशं कुबेर भवनोपमम् महेन्द्रधाम प्रतिमं नानापक्षिसमाकुलम् मेरुशृङ्गसमं सूतो रामवेश्म ददर्शः उपस्थितैः समाकीर्णं जनैरञ्जलिकारिभिः उपालाय समाक्रान्तैस्तथा जानपदैर्जनैः रामाभिषेकसुमुखैरुन्मुखैः समलङ्कृतम् महामेघसमप्रख्यमुदग्रं सुविभूषितम् नानारत्नसमाकीर्णं कुब्जकैरातकावृतम् समाजयुक्तेन रथेन सारथिर्नराकुलं राजकुलं विलोकयन् मरूथिना रामगृहाभिपातिना पुरस्य सर्वस्य मनांसि रञ्जयन् समासाद्य महाधनं महत्प्रहृष्टरोमा समभूव सारथिः मृगैर्मयूरैश्च समाकुलोल्बणं गृहं वरारहस्य शचीपतेरिव तत्र कैलासनिभास्वलङ्कृता प्रविश्य कक्ष्यास्त्रिदशालयोपमा यान्नरान् राममते स्थितान् बहूनपोह्य शुद्धान्तमुपस्थितो रथी तत्र शुश्राव च हर्षयुक्ता रामाभिषेकार्थयुता जनानां नरेन्द्रसूनोरभिमङ्गलार्थाः सर्वस्य लोकस्य गिरः प्रसृष्टाः महेन्द्रसद्मप्रतिमन्तु वेश्मरामस्य रम्यं मृगपक्षिजुष्टम् ददर्श मेरोरिव शृङ्गमुच्चं विभ्राजमानं प्रभया सुमन्त्रः उपस्थितैरञ्जलिकानिभिश्च सोपायनैर्जानपदैरनेकैः कोट्यापरार्धैश्च विमुक्तयानैः समाकुलं द्वारपथं ददर्श महामेघमहीधराभं प्रभिन्नमत्यङ्कुशमप्रसह्यम् रामोपमाह्यं रुचिरं ददर्श शत्रुञ्जयं नागमुदग्रकायं स्वलङ्कृतान् साश्वरथान् सकुञ्जरानमात्यमुख्यान् यपोह्यसूतसहितान् समन्ततः समृद्धमन्तः पुरमाविवेश त्रिकूटाचलमेघसन्निभं महाविमानोत्तमवेश्मसङ्घवत् वार्यमाणः प्रविवेश सारथिः प्रभूतरत्नम् अकरो यथा नवम् श्रीमद् रामायणे अयोध्याकाण्डे पञ्चदशः सर्गः ॐ आपदामपहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय राम जय जय राम स्वाहा इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संमितं पठेद्रामचरितं सर्वपापैः प्रमुच्यते श्रीमद्रमारमण गोविन्द गोविन्द अयोध्याकाण्डे षोडशः सर्गः रामप्रस्थानम् ॐ रामोरथमास्थाय सम्प्रहृष्टसुहृज्जनः पताकाध्वजसम्पन्नं महारहागरुधूपितम् पश्यन्नगरं श्रीमान् नानाजनसमाकुलं सगृहैरभ्रसङ्काशैः पाण्डरैरुपशोभितम् राजमार्गं ययो रामो मध्ये नागरुधूपितं चन्दनानां च मुख्यानामगरूणां च सञ्चयैः तमानां च गन्धानां क्षौमकोशाम्बरस्य च अविद्धाभिश्च मुक्ताभिरुत्तमैः स्फटिकैरपि शोभमानवसम्बाधं तं राजपथमुत्तमम् संवृतं विविधैः पण्यैर्भक्ष्यैः
मनुष्यैरुच्चावचैरपि प्रदर्शतं राजपथं दिवि देवपथं यथा दध्यक्षतः विर्लाजैर्धूपैर्चन्दनैः नानामाल्योपगन्धैश्च सदाभ्यर्चितचत्वरम् आशीर्वादान् बहून् शृण्वन् सुहृद्भिः समुदीरयन् चापि सम्पूज्य सर्वानेव नरान्ययो पितामहैराचरितं दधैव प्रपितामहैः तं मार्गमभिषिक्तोऽनुपालय यथा स्फलालिताः पित्रा यथा पूर्वैः पितामहैः सुखतरं रामे वत्स्यामः सति राजनी अलमध्ये भुक्तेन परमार्थैरलञ्चनः तथा पश्येम निर्यान्तं रामं राज्ये प्रतिष्ठितं ततो हि नः प्रियतरं नान्यत् किञ्चित् भविष्यति यथाभिषेको रामस्य राज्येनापि तेजसः एताश्चान्याश्च सुहृदामुदासीनः कथाः शुभाः सम्पूजनीशृण्वन्ययो रामो महापथम् न हि तस्मान्मनः कश्चित् चक्षुषी वानरोत्तमाः शक्नोत्यपाकृष्टुमतिक्रान्तेऽपि राघवे यश्च रामं न पश्येतु यञ्च रामो न पश्यति स भवेल्लोके स्वात्माप्येनं विगर्हते सर्वेषां हि सधर्मात्मा वर्णानां कुरुते दया चतुर्णां हि वयस्थानां तेन ते तमनुव्रताः चतुष्पथान् देवपथान् चैत्यान्यायतनानि च दक्षिणं परिहरन् जगाम नृपतेः सुतः सराजकुलमासाद्य मेघसङ्घोपमैः शुभैः प्रासादशृङ्गैर्विविधैः कैलासशिखरोपमैः आवारयद्भिर्गगनं विमानैरिव पाण्डरैः वर्धमानगृहैश्चापि रत्नजालपरिष्कृतैः तत्पृथिव्यां गृहवरं महेन्द्रभवनोपमम् राजपुत्रः पितुर्वेष्पप्रविवेश श्रियाज्वलन् सकक्ष्याधन्विभिर्गुप्तास्तिस्रोऽतिक्रम्य वाजिभिः सर्वाः समतिक्रम्य कक्ष्यादशरथात्मजः सन्निवर्त्य जनं सर्वं शुद्धान्तं पुनरभ्यगात् प्रविष्टे पितुरन्तिकं तदा जनस्य सर्वो मुदितो नृपात्मजे प्रतीक्षते तस्य पुनर्विनिर्गमं यथोदयं चन्द्रमसः सरित्पतिः श्रीमद् रामायणे अयोध्याकाण्डे 17 सर्गाः आपदामपहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् श्रीराम जय जय राम स्वाहा श्रीरामायेदन्नमम इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संविदं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते रमारमण गोविन्द गोविन्द ओम अथ अयोध्याकाण्डे 18 सर्गः वनवासनिदेशः ओम सतदर्शासने रामो विषण्णं पितरं शुभे कैकेयी सहितं दीनं मुखेन परिशुष्यता चरणौ पूर्वमभिवाद्य विनीतवत् ततो वन्दे चरणौ कैकेय्या सुसमाहितः इत्युक्त्वा च वचनं बाष्पपर्याकुलेक्षणः शशास नृपतिर्दीनो नेक्षितुं नाभिभाषितुं पूर्वं नरपतेर्दृष्ट्वा रूपं भयावहं रामोऽपि भयमापन्नः पदा स्पृष्ट्वेपन्नगम् इन्द्रियैरप्रहृष्टैस्तं शोकसन्तापकर्षितं निःश्वसन्तं महाराजं व्यथिता कुलचेतसं ूर्मिमालिनमक्षोभ्यन्तमिव सागरम् उपप्लुतमिवादित्यं मुक्तानुतमृषिं यथा चिन्त्यकल्पं हि पितुस्तं शोकमुपधारयन् बभूव समृद्धतरः समुद्र इव पर्वणि चिन्तयामास च तदा रामः पितृहिते रतः किं स्विदद्यैव नृपतिर्न मां प्रत्यभिनन्दति यदा मां पिता दृष्ट्वा कुपितोऽपि प्रसीदति तस्य मामद्य सम्प्रेक्ष्य किमायासः प्रवर्तते सदीन इव शोकार्तो विषण्णवदनद्युतिः कैकेयीमभिवाद्यैव रामो वचनमब्रवीत् पराद्धमाज्ञानाद्येन मे पिता कुपितस्तन्ममाचक्ष्वत्वं चैनं प्रसन्नमनाः किन्नु सदा मां प्रतिवत्सलः विवर्णवदनो दीनो न हि मामभिभाषते शारीरो मानसो वापि कश्चिदेन बाधते सन्तापो वाभितापो वा दुर्लभं हि सदा सुखम् कच्चिन्न किञ्चित् भरते कुमारे प्रियदर्शने शत्रुघ्ने वा महासत्त्वे मातॄणां वा महाशुभं दोषेण महाराजमकुर्वन् वा पितुर्वचः जीवितुं कुपिते नृपे पश्येत् प्रादुर्भावमिहात्मनः तस्मिन् वर्तेत प्रत्यक्षे सति दैवते चित्तेवर्षं किञ्चिदभिमानात् पिता मम उक्तो भवत्या कोपेन येनास्य लुलितं मनः एतदाचक्ष्वमे देवि तत्त्वेन परिपृच्छतः निमित्तमपूर्वोऽयं विकारो मनुजाधिपे उक्ता तु कैकेयी राघवेण महात्मना उवाचेदं सुनिर्लज्जा धृष्टमात्महितं वचः राजा कुपितो रामव्यसनं नास्य किञ्चन किञ्चिन्मनोगतं वस्य त्वद्भयान्नाभिभाषते
विभाषते प्रियं वक्तुं वाणी नास्योपवर्तते तदवश्यं त्वया कार्यं यदनेनाश्रुतं मम वाक्यं वरं दत्त्वा पुरा मामभिपूज्य पश्चात्तप्यते राजा यथान्यः प्राकृतस्तथा ददामीति वरं मम विशापतिः सन्यर्थं गतजले सेतुं वन्दितुमिच्छति धर्मबोधमिदं रामविदितं च सतामपि तत्सत्यन्नत्यजेद्राजा कुपितस्त्वत्कृते तदक्षिते राजा शुभं वा यदि वा शुभं करिष्यति ततः सर्वमाख्यास्यामि पुनस्त्वः त्वभीतं राज्ञा त्वयितं न विपत्स्यते ततोऽहमभिधास्यामि न ह्येष त्वयि वक्ष्यति एतत्तु वचनं श्रुत्वा कैकेय्या समुदाहृतम् उवाच व्यथितो रामस्तान् देवीन् नृपसन्निधौ धिन्नार्हसे देवि वक्तुं मामीदृशं वचः अहं हि वचनाद्राज्ञः पतेयमपि पावके विषयेयं विशन्तीक्ष्णं मज्जेयमपि चार्णवे नियुक्तो गुरुणा पित्रा नृपेण च हितेन च ब्रूहि वचनं देवि राज्ञो यदभिकाङ्क्षितं करिष्ये प्रतिजाने च नामोद्विर्नाभिभाषते मार्जवसमायुक्तमनार्या सत्यवादिनम् उवाच वामं कैकेयी वचनं भृशदारुणं पुरादैवासुरे युद्धे पित्रा ते मम राघव रक्षितेन वरौ दत्तौ सशल्येन महारणे प्रमे याचितो राजा भरतस्याभिषेचनं गमनं दण्डकारण्ये तव चाद्यैव राघव सत्यप्रतिज्ञं त्वं पितरं कर्तुमिच्छसि आत्मानं च नरश्रेष्ठ मम वाक्यमिदं शृणु सन्निदेशे पितुस्तिष्ठ यथानेन प्रतिश्रुतं त्वयारण्यं प्रवेष्टव्यं नववर्षाणि पञ्च च स्वभिषिच्येत यदेतदभिषेचनं तदर्थे विहितं राज्ञा तेन सर्वेण राघव वर्षाणि दण्डकारण्यमाश्रितः अभिषेकमिमं त्यक्त्वा जटाचीरधरोपसा कोसलपुरे प्रशास्तु वसुधाभिमा नानारत्नसमाकीर्णं सवाजिरथकुञ्जरा एतेन त्वां नरेन्द्रोऽयं कारुण्येन समाप्लुतः शोकसङ्क्लिष्टवदनो न शक्नोति निरीक्षितुम् एतत् कुरु नरेन्द्रस्य वचनं रघुनन्दना सत्येन महता रामतारयस्व नराधिपम् तस्यां परुषं वदन्त्यान्न चैव रामः प्रविवेश शोकम् प्रविव्यथे चापि महानुभावो राजा तु पुत्रव्यसनाभितप्तः श्रीमद् रामायणे अयोध्याकाण्डे 18 सर्गः ॐ आपदामपहर्तारं दातारं सर्वसम्पदां श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय राम जय जय राम स्वाहा इदं पवित्रं पापकं पुण्यं वेदैश्च संविदं रमण गोविन्द गोविन्द काण्डे 19 सर्गः रामप्रतिज्ञा ॐ तदप्रियामित्रवचनं मरणोपमं श्रुत्वा न विव्यथे रामः कैकेयीं चेदमब्रवीत् वस्तु गमिष्यामि वनं वस्तु महन्त्वितः जटाचीरधरो राज्ञः प्रतिज्ञामनुपालयन् ज्ञातुमिच्छामि किमर्थं मां महीपतिः नाभिनन्दति दुर्धर्षो यथा पूर्वमरिन्दमः त्वया कार्यो देवि ब्रूहि तवाकृतः यास्यामि भवसुप्रीता वरं चीरजटाधरः तेन गुरुणा पित्रा कृतज्ञेन नृपेण च नियुज्यमानो विश्रब्धः किन्न कुर्यामहं अलीकं मानसन्तेकं हृदयं दहतीव मे मन्नाहमां राजा भरतस्याभिषेचनं सीतां राज्यं च प्राणानिष्टान् धनानि च पृष्टो भ्रात्रे स्वयं दद्यां भरताय प्रचोदितः मनुजेन्द्रेण स्वयं पित्रा प्रचोदितः तव च प्रियकामार्थं प्रतिज्ञामनुपालयन् आश्वासय श्रीमन्तं किन्विदं महीपतिः वसुधासक्तनयनो मन्दमश्रूणि मुञ्चति गच्छन्तु चैवानैतं दूता शीघ्रवैर्हयैः मातुलकुलात् तद्दैव दण्डकारण्यमेषोऽहमितो गच्छामि सत्वरः पितृवाक्यं समावस्तुं चतुर्दश साधुष्टातस्य तद्वाक्यं श्रुत्वा रामस्य कैकेयी स्थानं शुद्धधानाय त्वरयामास राघवम् एवं भवतु यास्यन्ति दूता शीघ्रवैर्हयैः भरतं मातुलकुलादुपावर्तयितुं नराः अहं क्षयं मन्ये नोत्सुकस्य विलम्बनं राम तस्मादितः शीघ्रं वनं त्वं गन्तुमर्हसि क्रीडान्वितस्वयं यच्छनुपस्तान्नाभिभाषते नैतत्किञ्चिन्नरश्रेष्ठमन्युरेषोपनीयता यावत्पन्नवनय्यातः पुरादस्मादभित्वरन् तावन्नते रामस्यास्य ते भोक्ष्यसेऽपि वा विश्वस्य राजा शोकपरिप्लुतः मूर्छितोऽन्यपतत्तस्मिन् पर्यङ्के हेमभूषिते आवोऽप्युत्थाय राजानं कैकेय्याभिप्रचोदितः दशयेवाहतो जाजीवनं गन्तुं कृतत्वरः तदप्रियमनार्याया वचनं दारुणोदयम् श्रुत्वा गतव्यथो रामः कैकेयीं वाक्यं
वाक्यमब्रवीत् देवि लोकमापस्तु मुत्सहे ऋषिभिस्तुल्यं केवलं धर्ममास्थितं किञ्चित् शक्यं कर्तुं प्रियं मया प्राणानपि परित्यज्य सर्वथा कृतमेव तत् धर्मचरणं किञ्चिदस्ति महत्तरम् यथा पितरशुश्रूषा तस्य वा वचनक्रिया भवता भवत्या वचनादहं मने वत्स्यामि विजने वर्षाणि चतुर्दश मयि कैकेयी किञ्चिदाशंससे गुणम् यत्र जानमवोचस्त्वममेश्वरतरा सती यावन्मातरमापृच्छे सीतां चानुनयाम्यहं ततोऽद्यैव गमिष्यामि दण्डकानां महद्वनं पालयेद्राज्यं शुश्रूषेच्च पितुर्यथा भवत्या कर्तव्यं स हि धर्मः सनातनः रामस्य वचः श्रुत्वा भृशं दुःखहतः पिता शोकादशक्नुमन्वक्तुं प्ररुरोधमहास्वनम् रामो विसंज्ञस्य पितुः तथा कैकेय्याश्चाप्यनार्याया निश्चक्राम महाद्युतिः रामः पितरं कृत्वा कैकेयीं च प्रदक्षिणं निष्क्रम्यान्तः पुरस्तस्मात् स्वन्ददर्शसुसृजनम् बाष्परिपूर्णाक्षः पृष्ठतो न जगामः लक्ष्मणः परमक्रुद्धः सुमित्रानन्दवर्धनः अभिषेचनिकं भाण्डं कृत्वा रामः प्रदक्षिणं शनैर्जगामसापेक्षो दृष्टिं तत्र विचालयन् चास्य महतीं लक्ष्मीं राज्यनाशोपकर्षति लोककान्तस्य कान्तत्वात् शीतरश्मेरिवक्षपालनं कामस्य त्यजश्रवसुन्धरा सर्वलोकातिगस्येन लक्ष्यते चित्तविक्रिया शुभं छत्रं यजने तस्मनं कृते विसर्जयित्वा स्वजनं रथं पौरांस्तथा जनान् धारयन् मनसा दुःखमिन्द्रियाणि निगृह्य च प्रविवेशात्मवान् वेश्ममातुरप्रियशं शिवा सर्वोऽप्यभिजनः श्रीमान् श्रीमतः सत्यवादिनः नालक्षयत रामस्य किञ्चिदाकारमानले च महाबाहो नजहो हर्षमात्मनः शारदः समुदीर्णांशुश्चन्द्रस्तेज इवात्मजम् वाचा मधुरया रामः सर्वं सम्मानयञ्जनम् मातुः समीपं धर्मात्मा प्रविवेश महायशाः गुणैः समतां प्राप्तो भ्राता विपुलविक्रमः सौमित्रेणुवव्राजधारयन् दुःखमात्मजम् प्रविश्यवेश्मातिभृशं मुदान्वितं समीक्ष्यतां चार्थविपत्तिमागता न चैव रामोऽत्र जगाम विक्रियां सुहृज्जनस्यात्मविपत्तिशङ्कया श्रीमद् रामायणे अयोध्याकाण्डे 19 सर्गः आपदापहर्तारं दातारं सर्वसम्पदां विरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय राम जय जय राम स्वाहा श्रीरामाय नमः इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते श्रीभद्रमारमण गोविन्द गोविन्द श्रीराम जय जय राम श्रीराम जय जय राम अथ अयोध्याकाण्डे 20 सर्गः ॐ तस्मिंस्तु पुरुषव्याघ्रे निष्क्रामति कृताञ्जलौ आर्तशब्दो महाञ्जज्ञे स्त्रीणामन्तःपुरे तदा चोदितः पित्रा सर्वस्यान्तः पुरस्य च गतिर्यशरणं चापि सरामोऽद्य प्रपत्स्यति कौसल्यायां यथा युक्तो जनन्यां वर्तते सदा तथैव वर्तते स्मासु जन्म प्रभृतिराघवः क्रुध्यभिषप्तोऽपि क्रोधनीयानि वर्जयन् क्रुद्धान् प्रसादयन् सर्वान् स इतोऽद्य प्रवत्स्यति बुद्धिर्पतनो राजातीवलोकं चरत्यलयम् योगतिं सर्वलोकानां परित्यजति राघवम् सर्वामहिष्यस्ता विवत्सा इव धेनवः पतिमा चुक्रुषुश्चैव सस्वरं चापि मुचुक्रुषुः पुरे घोरमार्दशब्दं महीपतिः पुत्रशोकाभिसन्तप्तः श्रुत्वा व्याली यतासने रामस्तु भृशयानस्तो निश्वसन्निव कुञ्जरः जगामसहितो भ्रात्रा मातुरन्तः पुरं वशी सोपश्यत् पुरुषं तत्र वृद्धं रामपूजितम् उपविष्टं गृहद्वारे तिष्ठतश्चापरान् बहून् पुष्पैव तु तदा रामं ते सर्वे सहसोत्थिताः जयेन जयतां श्रेष्ठं वर्धयन्ति स्म राघवम् प्रविश्य प्रथमां कक्ष्यां द्वितीयायां तदर्शसः ब्राह्मणान् वेदसम्पन्नान् वृद्धान् राज्ञाभिसत्कृतान् रामस्तान् वृद्धां तृतीयायां तदर्शसः स्त्रियो वृद्धाश्च बालाश्च द्वाररक्षणतत्पराः प्रहृष्टास्ताः प्रविश्य च गृहं स्त्रियः निवेदयन् तत्त्वरिता राममातुः प्रियं तदा कौसल्यापि तदा देवी रात्रिं स्थित्वा समाहिता प्रभाते त्वकरोत्पूजां विष्णोः पुत्रहितैषिणी अवसना हृष्टा नित्यं व्रतपरायणा अग्निं जुहोति स्म तदा मन्त्रवत्कृतमङ्गला प्रविश्य तदा रामो मातुरन्तः पुरं शुभं ददर्श मातरं तत्र हावयन्तीं हुताशनम् देवकार्यनिमित्तं च तत्रापश्यत् समुद्यता दध्यक्षतघृतं चैव मोदकान् हविषस्तथा राजान् माल्यानि शुक्लानि पायसं कृसरं तथा समिधः पूर्णकुम्भांश्च ददर्श रघुनन्दनः शुक्लक्षौमसंवीतां व्रतयोगेन कर्षिता तर्पयन्तीं ददर्शाद्भिर्देवतां
परवर्णिनीम् साचिरस्यात्मजं दृष्ट्वा मातृनन्दनमागतम् अभिचक्राम संहृष्टा किशोरं बडबा यथा समातरमभिक्रान्तामुपसङ्गृह्य राघवः परिष्वक्तश्च बाहुभ्यामुपाघ्रातश्च मूर्धनि उवाच दुराधर्षं राघवं सुतमात्मनः कौसल्या पुत्रवात्सल्यादिदं प्रियहितं वचः बुद्धानां धर्मशीलानां राजर्षीणां महात्मनां प्राप्नुह्यायुश्च कीर्तिं च धर्मं चाप्युचितं कुले सत्यप्रतिज्ञं पितरं राजानं पश्य राघव अद्यैव हि त्वां धर्मात्मा यौवराज्येऽभिषेक्ष्यति समालभ्य भोजनेन निमन्त्रितः मातरं राघवः किञ्चित् प्रासार्याञ्जलिमाब्रवीत् स्वभावविनीतश्च गौरवाच्च तदा रतः प्रस्थितो दण्डकारण्यमाप्रष्टुमुपचक्रमे देवि नूनं जानीषे महद्भयमुपस्थितम् इदं तव च दुःखाय वैदेह्या लक्ष्मणस्य च भविष्ये दण्डकारण्यं किमनेनासनेन मे इष्टरासनयोग्यो हि कालोऽयं मामुपस्थितः वर्षाणि वत्स्यामि विजने वने मधुमूलफलैर्जीवन् हित्वा मुनिव्रतामिषम् भरताय महाराजो यौवराज्यं प्रयच्छति मां पुनर्दण्डकारण्ये विवासयति तापसम् षष्ठाष्टौ च वर्षाणि वत्स्यामि विजने वने आसेवमानो वन्यानि फलमूलैश्च वर्तयन् पपात सहसा देवी देवतेव दिवश्च्युता तामस्तोत्थापयामास मातरं गतचेतसम् पांसु कुण्ठित सर्वाङ्गीं विममर्श च पाणिना उवाच पुरुषव्याघ्रमुपशृण्वति लक्ष्मणे अस्मदुःखतमो पश्येयमहमप्रजा प्रजास्मीति सन्तापो ह्यन्यः पुत्र विद्यते कल्याणं सुखं वापति पौरुषे पुत्रे तु पश्येयमिति रामा स्थितं मया मनोज्ञानि वाक्यानि हृदयच्छिदा अहं श्रोष्ये सपत्नीनामवराणां वरासति दुःखतरं किं नु प्रमदानां भविष्यति मम शोको विलापश्च यादृशोऽयमनन्तकः महमासं दिनाकृता किं पुनः प्रोषिते तातद्ध्रुवं मरणमेव मे अत्यन्तं निगृहीतास्मि भक्तुं नित्यमवन्तिता परिवारेण कैकेय्याः समावाप्यथ वामरा यो हि मां सेवते कश्चिदथवाप्यनुवर्तते कैकेय्याः पुत्रमन्वीक्ष्य स जनो नाभिभाषते क्रोधतया तस्यात् कथं नु खरवादिति कैकेय्यावदनं द्रष्टुं पुत्रशक्ष्यामि दुर्गतः वर्षाणि तव जातस्य राघवा तानि प्रकाङ्क्षन्त्या मया दुःखपरिक्षयम् तदक्षयमहं दुःखं नोत्सहे सहितुं चिरम् विप्रकारं सपत्नीनामेवं जीर्णापि राघव पश्यन्ति तव मुखं परिपूर्ण शशिप्रभं कृपणावर्तयिष्यामि कथं कृपणजीविका योगेश्च परिश्रमैः दुःखं संवर्धितो मोहं त्वं हि दुर्गतया मया स्थिरन्तु हृदयं मन्ये ममेदं यन्न दीर्यते प्रावृषीव महानद्या स्पृष्टं कूलं नवाम्भसा वैवरोनं मरणं न विद्यते न चावकाशोऽस्ति गमक्षये मम तदन्तकोद्यैव न माञ्जिहीर्षति प्रसह्य सिंहो रुदतीं मृगीमिव स्थिरं हिरोनं हृदयं ममासनं न भिद्यते यद्भुवि नावदीर्यते अनेन दुःखेन च देहमर्पितं ध्रुवं ह्यकाले मरणं न विद्यते इदन्तु दुःखं यदनर्थकानि मे व्रतानि दानानि च संयमाश्च तपश्च दत्तं यदपत्यकारणात् सुनिष्फलं बीजमिवोत्त काले मरणं स्वयेच्छया लभेत कश्चित् गुरुदुःखदर्शितः गताहमद्यैव परेत संसदं विना त्वया धेनुरिवात्मजेन वै जीवितमद्य मे वृथा त्वया विना चन्द्रनिभाननप्रभा अनुव्रजिष्यामि वनं त्वयैव गौः सुदुर्बलावत्सविवानुकाङ्क्षया सखमर्षिता तदा बहुविलापसमीक्ष्य राघवं व्यसनमुपनिशां सा महत्सुतमिव बद्धमवेक्ष्य किन्नरी श्रीमद्रामायणे अयोध्याकाण्डे 30 सर्गः ॐ आपदामपहर्तारं दातारं सर्वसम्पदां भूयो भूयो नमाम्यहम् श्रीराम जय राम स्वाहा इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संवितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते इंदिरारमण गोविन्द गोविन्द। अथ अयोध्याकाण्डे 21 सर्गः कौसल्या लक्ष्मण प्रतिबोधनम् ओम तथा जनपन्तीतां कौसल्यां राममातरम् उवाच लक्ष्मणो दीनस्तत्कारसदृशं वचः त्यक्त्वा राज्यश्रियं गच्छेत् स्त्रिया वाक्यवशङ्गतः परितश्च वृद्धश्च विषयैश्च प्रदर्शितः नृपः किमिव न ब्रूयाच्चोद्यमानः समन्मथः अस्यापराधं पश्यामि नापि दोषं तथाविधम् येन निर्वास्यते राष्ट्राद् वनवासाय राघवः
पश्याम्यहं लोके परोक्षमपि यो नरः सुमित्रोऽपि निरस्तोऽपि योऽस्य दोषमुदाहरेत् देवकल्पमृजन्तां परिपूर्णामपि वत्सलम् अवेक्षमाणः को धर्मं त्यजेत् पुत्रमकारणात् वचनं राज्ञः पुनर्बाल्यमुपेयुषः पुत्रः को हृदये कुर्याद् राजवृत्तमनुस्मरन् यावदेव न जानाति कश्चिदर्थमिमं नरः तावदेव मया सार्धम् आत्मस्थं कुरु शासनम् मया पार्श्वे सधनुषा तव गुप्तस्य राघव तत्समर्थोऽधिकं कर्तुं कृतान्तस्येव तिष्ठतः करिष्यामि मां सर्वामयोध्यां मनुजर्षभः करिष्यामि शरैस्तीक्ष्णैर्यदि स्थास्यति विप्रिये तस्याधक्ष्यो वायो वास्य हितमिच्छति सर्वानेव हनिष्यामि मृदुर्हि परिभूयते प्रोत्साहितोऽयं कैकेय्या सदुष्टो यदि नः पिता अमित्रभूतो निस्सङ्गं मध्यतामपि दूरोऽप्यवलिप्तस्य कार्याकार्यपजानतः उत्पथं प्रतिपन्नस्य कार्यं भवति शासनम् बलवेशमाश्रित्य हेतुं वा पुरुषर्षभः दातुमिच्छति कैकेय्यै राज्यं स्थितमिदं तथा मया चैव कृत्वा वैरमनुत्तमम् कास्य शक्तिश्रियं दातुं भरतायारिणाशना अनुरक्तोऽस्मि भावेन भ्रातरं देवि तत्त्वतः सत्येन धनुषा चैव दत्तेनेष्टेन ते शपे दीप्तमग्निवरण्यं वा यदि रामः प्रवेक्ष्यति प्रविष्टं तत्र मां देवि त्वं पूर्वमवधारय हरामिवीर्यात् दुःखं ते तपः सूर्य इवोदितः देवी पश्यतु मे वीर्यं राघवश्चैव पश्यतु हरिष्ये पितरं वृद्धं कैकेय्यासक्तमानसं कृपणं चास्थिरं बालं वृद्धभावेन गर्हितम् वचनं श्रुत्वा लक्ष्मणस्य महात्मनः उवाच रामं कौसल्या रुदन्ती शोकलालसा सेवतनं पुत्र लक्ष्मणस्य शतन्वया यदत्रानन्तरं कार्यं कुरुष्व यदि रोचते धर्म्यं च श्रुत्वा सपत्न्या मम भाषितं विहाय शोकसन्तप्तां मां मनं गन्तुमर्हसि धर्मज्ञ यदि धर्मिष्ठो धर्मं चरितुमिच्छसि शुश्रूष मामि हस्तत्वं चरधर्ममनुत्तमम् शुश्रूषधननीं पुत्रस्वगृहे यतो वसन् परेण तपसा युक्तः काश्यपस्त्रिदिवं गतः राजा पूज्यस्ते गौरवेण तथा ह्यहम् त्वान्नाहमनुजानामि न गन्तव्यमितो वनम् योगान्न मे कार्यं जीवितेन सुखेन वा त्वया सह मम श्रेयस्तृणानामपि यदि त्वय्यास्यसि वरं त्यक्त्वा मां शोकलालसा अहं प्रायमिहाशिष्येन हि रक्ष्यामि जीवितम् तस्त्वं प्राप्स्यसे पुत्रनिरयं लोकविश्रुतं ब्रह्महत्यामि वा धर्मात् समुद्रस्सरितां पतिः पत्नीं तथा दीनां कौसल्यां जननीं ततः उवाच रामो धर्मात्मा वचनं धर्मसंहितम् नास्ति शक्तिः पितुर्वाक्यं सपतिक्रमितुं मम प्रसादये त्वां शिरसा गन्तुमिच्छाम्यहं वनम् ऋषिणा च पितुर्वाक्यं कुर्वता व्रतचारिणा गौहता जानता धर्मं कण्डुनापि विपश्चिता अस्माकं च कुले पूर्वं सकरस्याज्ञया पितुः खनद्भिः सागरैर्भूमिमाप्तः सुमहान् वधः रामेण रेणुका जननी स्वयं कृता परशुनार्येण पितुर्वचनकारिणा देवैरन्यैश्च बहुभिर्देवि देवसमैः कृतं पितुर्वचनमक्लीबं करिष्यामि पितुर्हितम् एतैरपि कृतं देवि ये मया धर्मपूर्वन्ते प्रतिकूलं प्रवर्तये पूर्वैरयमभिप्रेतो गतो मार्गोऽनुगम्यते मया कार्यं क्रियते भुविनान्यथा पितुर्हि वचनं कुर्वन्न कश्चिन्नाम हीयते मुक्त्वा जननीं लक्ष्मणं पुनरब्रवीत् वाक्यं वाक्यविदां श्रेष्ठः श्रेष्ठः सर्वधनुष्पतः जानामि मयि स्नेहमनुत्तमम् विक्रमं चैव सत्त्वं च तेजस्य सुदुरासदम् महद्दुःखमतुलं शुभलक्षणम् अभिप्रायमविज्ञाय सत्यस्य च शमस्य च परमो लोके धर्मे सत्यं प्रतिष्ठितं धर्मसंश्रितमेतच्च पितुर्वचनमुत्तमम् पितुर्वाक्यं मातुर्वा ब्राह्मणस्य वा न कर्तव्यं वृथा वीरधर्ममाश्रित्य तिष्ठता वक्ष्यामि पितुर्नियोगमतिवर्तितुं पितुर्हि वचनाद् वीरकैकेय्याहं प्रचोदिता धर्ममाश्रयमातैक्ष्ण्यं मद्बुद्धिरनुगम्यता भ्रातरं लक्ष्मणाग्रजः उवाच भूयः कौसल्यां प्राञ्जलिः शिरसा नतः स्वमां देवि गमिष्यन्तमितो वनम् शासितासि मम प्राणैः कुरु स्वस्त्ययनानि मे प्रतिज्ञष्टवनात् पुनरेष्याम्यहं पुरी ययातिरिव राजर्षिः पुराहित्वा पुनर्दिवम् शोकसंहार्यतां मातः हृदये साधुमाश्रितः वनमासादिहयिष्यामि पुनः कृत्वा पितुर्वचः मया च वैदेह्या लक्ष्मणेन सुमित्रया पितुर्नियोगे स्थातव्यमेष धर्मः सनातनः संहृत्य संभारान् दुःखं हृदि निगृह्य च कृता बुद्धिर्मम धर्म्यानुवर्त्यत माता सुधर्म्यमव्यक्रमविक्रमं च मृतेव संज्ञां प्रतिलभ्य देवी समीक्ष्य रामं पुनरित्युवाच दैवते पुत्रपिता तथाहं गुरुस्वधर्मेण सुहृत्तया च नत्वा जानामि न मां विहाय सुदुःखितामर्हसि गन्तुमेवम् श्रेयो मुहूर्तं तव सन्निधानं ममेह कृत्स्नादपि जीवलोकाः भूयः प्रज्ज्वालविलापमेनं निशम्य रामः करुणं जनन्या
धर्मे स्थितो धर्म्यमुवाच वाक्यं यथा स एवार्हति तत्र वक्तुम् अहं हि ते लक्ष्मण नित्यमेव जानामि भक्तिं च पराक्रमं च मम त्वभिप्रायमसन्निरीक्ष्य मात्रा सहाभ्यर्दसि मां सुदुःखम् धर्मार्थकामाः किल जीवलोके समीक्षिता धर्मफलोदयेषु ये तत्र सर्वे स्युरसंशयं मे भार्येव वश्याभिमता सुपुत्रा यस्मिंस्तु सर्वे स्युरसन्निविष्टा धर्मो यतस्यात् तदुपक्रमेत वेश्यो भवत्यर्थपरो हि लोके कामात्मता खल्वपि न प्रशस्ता पिता च वृद्धः क्रोधात् प्रहर्षाद्यनिवात् कामात् यद्व्यादिशेत् कार्यमवेक्ष्य धर्मं कस्तन्न कुर्यादनुशंसम् सर्वैः शक्नोमि पितुः प्रतिज्ञामिमां कर्तुं सकलां यथावत् सह्यावयोस्तात गुरुर्नियोगे देव्याश्च भर्ता सगतिः स धर्मः पुनर्जीवति धर्मराजे विशेषतः स्वे पथि वर्तमाने देवी मया सार्थमिवोपगच्छेत् कथं स्मितन्याभिधमेव नारी सामानुमन्यस्वमनं व्रजन्तं कुरुष्वरस्वस्त्येनानि देवी यथा समाप्ते पुनराव्रजेयं यथा हि सत्येन पुनर्ययाति शोक्यहं केवलराज्यकारणान्न पृष्ठतः कर्तुमलं महोदय दीर्घकालेन तु देवि जीविते वृणेव रामात् प्रसादयन्दरवृषभस्वमातरं पराक्रमाज्जिगमिषुरेव दण्डकात् अथानुजं भृशमनुषास्य दर्शनं चकारतां हृदि जननीं प्रदक्षिणम् श्रीमद्रामायणे अयोध्याकाण्डे एकविंशः सर्गः ॐ आपदापहर्तारं दातारं सर्वसम्पदां काभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय जय राम स्वाहा इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितं यः पठेद् रामचरितं सर्वपापैः प्रमुच्यते इंदिरारमण गोविंद अथ अयोध्याकाण्डे 12 सर्गः दैव प्राबल्यम् ॐ अथरं यथयादीनं सविशेषमवर्षितं श्वसन्तमिव नागेन्द्रं रोषविस्फारिते क्षणम् रामसौमित्रं सुहृदं भ्रातरं प्रियं वाचेदं सधैर्येण धारयन् अवमानं निरस्येवं गृहीत्वा हर्षमुत्तमम् सर्वं विसर्जय क्षिप्रं गुरुकार्यं निरत्ययम् सौमित्रेयोऽभिषेकार्थे मम संभार संभ्रमः अभिषेक निवृत्त्यर्थे सोऽस्तु संभार संभ्रमः स्यामदभिषेकार्थे मानसं परितप्यते माता सा मे यथा न स्यात् सविशङ्का तथा कुरु तस्याः शङ्कामयं दुःखं मुहूर्तमपि नोत्सहे मनसि प्रतिसञ्जातं सौमित्रेऽहमुपेक्षितुम् बुद्धिपूर्वं बुद्धं स्मरामिह कदाचन मातॄणां वा पितृवाहं कृतमल्पं च विप्रियम् सत्याभिसन्धश्च नित्यं सत्यपराक्रमः परलोकभयात् भीतो निर्भयोऽस्तु पिता मम तस्यापि भवेस्मिन् कर्मण्य प्रतिसंहृते सत्यन्नेति मनस्तापस्तस्य तापश्च पेच्चमा विधानं तस्मात् संहृत्य लक्ष्मणा अन्वगेहामहमिच्छामि वनं गन्तुमितः पुनः राजनादत्य कृतकृत्यानुपात्मजा सुतं भरतमव्यग्रमभिषेचयतां ततः यथैरण्यं च कैकेय्या भविष्यति तन्तु नार्हामि संक्लेष्टुं प्रव्रजिष्यामि माचिरम् राज्यस्य च वितीर्णस्य पुनरेव निवर्तने कथं स्यात् मम पीडने भावो न दैवोऽयं कृतान्तभितो भवेत् जानासि यथा सौम्यमातृष्वमान्तरं भूतपूर्वो विशेषो वा तस्यामयि सुतेऽपि वा सोऽभिषेकनिवृत्तैः प्रवासार्थैश्च दुर्मचैः उग्रैर्वाक्यैरहं दस्यानान्यद्दैवात् समर्थये प्रकृतिसम्पन्ना राजपुत्री तथा गुणा ब्रूयात् सा प्राकृतेव स्त्रीमत्पीडां भर्तृसन्निधौ यदचिन्त्यं तु तद्दैवं भूतेष्वपि न हन्यते व्यक्तं मयि च तस्याञ्च पतितो हि विपर्ययः देवेन सौमित्रे योद्धुमुत्सहते पुमान् यस्य न ग्रहणं किञ्चित् कर्मणोऽन्यन्य दृश्यते दुःखे भयक्रोधलाभालाभो भयाभयो यच्च किञ्चित् तथा भूतं ननु दैवस्य कर्म तत् तपसो देवेनाभिप्रवैदिता उत्सृज्य नियमां स्त्रीव्रान् प्रवर्तते निवर्त्यारम्भमारब्धं ननु दैवस्य कर्म तत् तत्पया बुद्ध्या संस्तभ्यात्मानमात्मना याहतेऽप्यभिषेके मे परितापो न विद्यते प्रतिसंहारय क्षिप्रमभिषेकजनीं मम लक्ष्मणतापस्ये व्रतस्नानं भविष्यति उद्धृतं मे स्वयं तोयं व्रतादेशं करिष्यति राज्यं वावनवासो महोदयः दैवाभिपन्ना हि वदत्यनिष्टं जानासि दैवं च तथा प्रभावम् श्रीमद्रामायणे अयोध्याकाण्डे 12 सर्गः
ॐ आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्रीराम जय राम जय जय राम स्वाहा श्रीरामाय नमः इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संविदं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते रमारमण गोविन्द ॐ